अष्टमः सर्गः मन्थरोपजापः मन्थरा त्वभ्यसूयैनामुत्सृज्याभरणं च तत् उवाचेदन्ततो वाक्यं कोपदुःखसमन्विता हर्षं किमिदमस्थाने कृतवत्स्यसि बालिषे शोकसागरमध्यस्थामात्मानं नावबुध्यसे मनसा प्रहसामि त्वां देवि दुःखार्दिता सति यच्छोचितव्ये दृष्टासि प्राप्येदं व्यसनं महत् शोचामि दुर्मतित्वन्ते का हि प्राज्ञा प्रहर्षयेत् अरे सपत्नी पुत्रस्य वृद्धिं मृत्योरिवागतां भरतादेव रामस्य राज्यसाधारणाद्भयं तद्विचिन्त्य विषण्णास्मि भयं भीताद्धिजायते लक्ष्मणो हि महेश्वासो रामं सर्वात्मना गतः शत्रुघ्नश्चापि भरतं काकुत्स्थं लक्ष्मणो यथा प्रत्यासन्नक्रमेणापि भरतस्येव भामिनी राज्यक्रमो विप्रकृष्टस्तयोस्तावद्यवीयसोः विदुषक्षत्रचारित्रे प्राज्ञस्य प्राप्तकारिणः भयात् प्रवेपे रामस्य चिन्तयन्ति तवात्मजं सुभगा खलु कौसल्या यस्याः पुत्रोऽभिषेक्षते यौवराज्येन महता श्वः पुष्येण द्विजोत्तमैः प्राप्तामसुमतीं प्रीतिं प्रतीतान्तां हतत्विषम् उपस्थापयसि कौसल्यां दासीवत्त्वां कृताञ्जलिः एवञ्च त्वं सहस्माभिस्तस्याः प्रेष्या भविष्यसि पुत्रश्च तव रामस्य प्रेषभावं गमिष्यति हृष्टाः खलु भविष्यन्ति रामस्य परमास्त्रियः अप्रहृष्टा भविष्यन्ति स्नुषास्ते भरतक्षये तान् दृष्ट्वा परमप्रीता ब्रुवन्ति मन्थरान्ततः रामस्येव गुणान् देवी कैकेयी प्रशंसः धर्मज्ञो गुरुबिर्दान्तः कृतज्ञः सत्यवाक्शुचिः रामो राज्ञः सुतो ज्येष्ठो यौवराज्यमतोऽर्हति भ्रातॄन् भृत्यांश्च दीर्घायुः पितृवत् पालयिष्यति सन्तप्यसे कथं कुब्जे श्रुत्वा रामाभिषेचनम् भरतश्चापि रामस्य ध्रुवं वर्षशतात् परं पितृपितामहं राज्यं प्राप्नुयात् पुरुषर्षभः सत्वमभ्युदये प्राप्ते दह्यमानेव मन्थरे भविष्यति च कल्याणे किमर्थं परितप्यसे यथा मे भरतो मान्यस्तथा भूयोऽपि राघवः कौसल्यातोऽतिरिक्तं च सा तु शुश्रूषते हि मां राज्यं च यदि रामस्य भरतस्यापि तत्तदा मन्यते हि यथात्मानं तथा भ्रातॄंश्च राघवः कैकेय्या वचनं श्रुत्वा मन्थरा भृशदुःखिता दीर्घमुष्णं विनिश्वस्य कैकेयीमिदमब्रवीत् अनर्थदर्शिनी मौख्यैर्नात्मानमवबुध्यसे शोकव्यसनविस्तीर्णे मज्जन्ति दुःखसागरे भविता राघवो राजा राघवस्य च यः सुतः राजवंशात्तु भरतः कैकेयी परिहास्यते न हि राज्ञः सुता सर्वे राज्ये तिष्ठन्ति भामिनी स्थाप्यमानेषु सर्वेषु सुमहाननयो भवेत् तस्माज्ज्येष्ठे हि कैकेयी राज्यतन्त्राणि पार्थिवाः स्थापयत्यन्तनवद्याङ्गी गुणावस्त्वितरेषु च आसावत्यन्तनिर्भग्नस्तव पुत्रो भविष्यति अनाथवत्सुकेभ्यश्च राजवंशाच्च हास्यते साहन्त्वदर्थे सम्प्राप्ता त्वं तु मान्नावबुध्यसे सपत्निवृद्धौ यामे त्वं प्रदेयं दातुमिच्छसि ध्रुवं तु भरतं रामः प्राप्य राज्यमकण्टकं देशान्तरन्नाययिता लोकान्तरमथापि वा बाल एव हि मातुल्यं भरतो नायितस्त्वया सन्निकर्षाच्च सौहार्दं जायते स्थावरेष्वपि भरतस्याप्यनुवशः शत्रुघ्नोऽपि समङ्गतः लक्ष्मणो हि यथा रामं तथासो भरतं गतः श्रूयते च द्रुमः कश्चिच्चेत्तव्यो वनजीविभिः सन्निकर्षादिकीर्षाभिर्मोचितः परमाद्भयात् गोप्ता हि रामं सौमित्रिर्लक्ष्मणं चापि राघवः अश्विनोरिव सौभ्रात्रन्तयोर्लोकेषु विश्रुतं तस्मान्न लक्ष्मणे रामः पापं किञ्चित् करिष्यति रामस्तु भरते पापं कुर्यादिति न संशयः तस्माद्राजगृहोद्देवि वनं गच्छतु मे सुतः एतद्धि रोचते मह्यं भृशं चापि हितं तव एवं ते ज्ञातिपक्षस्य श्रेयश्चैव भविष्यति यद्धि चेद्भरतो धर्मात् पितरं राज्यमवाप्स्यति स ते सुखोचितो बालो रामस्य सहजो रिपुः समृद्धार्थस्य नाष्टार्थो जीविष्यति कथं वशे आभिद्रुतममारण्ये सिंहेन गजयूथपं
प्रच्छाद्यानं रामेण भरतं त्रातुमर्हसि दर्पान्निराकृता पूर्वं त्वया सौभाग्यवक्तया राममात्मा सपत्नी ते कथं वैरन्नयातयेत् यदा हि रामः पृथिवीमवाप्स्यसि प्रभूतरत्नाकरशैलपत्तनां तदा गमिष्यस्य शुभं पराभवं सहैव दीना भरतेन भामिनी यदि हि रामः पृथिवीमवाप्स्यति ध्रुवं प्रनष्टो भरतो भविष्यति अतो हि सञ्चिन्तय राज्यमात्मजे परस्य चैवाद्य विवासकारणम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे मन्थरो जापो नाम अष्टमः सर्गः।